विष्णुभट्टकथा। चन्दनपुरं किञ्चन लघुसंस्थानम्। तस्य संस्थानस्य अधिपतिः कमलचन्द्रः। सः कवीन्, पण्डितान्, कलाविदः च आदरेण पश्यन् उत्तमः अधिपतिः इति ख्यातिं प्राप्तवान् आसीत्। मुरलीनाथः चन्दनपुरसंस्थानस्य प्रख्यातेषु कविषु अन्यतमः। आत्मनः कविताशक्त्या विवरणचातुर्येण च सः कमलचन्द्रस्य आत्मीयतां सम्पादितवान् आसीत्। मुरलीनाथस्य उत्कर्षम् अन्ये कवयः न सहन्ते स्म। लोकानुभवेन वयसा च मुरलीनाथस्य अपेक्षया ये ज्येष्ठाः आसन् ते एतं द्विषन्ति स्म। गच्छता कालेन मुरलीनाथस्य विवाहः अभवत्। मुरलीनाथस्य पत्नी चन्दनपुरतः किञ्चित् दूरे विद्यमानस्य गौरीपुरस्य रामचन्द्रस्य अद्वितीयपुत्री आसीत्। तस्याः नाम गीतादेवी। विवाहानन्तरम् अल्पकालाभ्यन्तरे एव गीतादेवी मुरलीनाथस्य अन्तरङ्गस्य भावं ज्ञात्वा दिग्भ्रान्ता अभवत्। यतः भावुकस्य उत्तमस्य चापि मुरलीनाथस्य मनसि स्त्रीणां विषये अनादरः तया दृष्टः। एतं विषयम् अज्ञात्वा द्वित्रवारं मुरलीनाथस्य काव्यरचनसमये सा मध्ये किमपि उक्तवती आसीत्। तदा मुरलीनाथः पत्नीं तर्जयन् ततः प्रेषितवान् आसीत्। दिनानि गतानि। धनुर्मासः आरब्धः। पण्डितः रामचन्द्रः पुत्रीं नेतुं जामातृगृहम् आगत्य सपत्नीकः मम गृहम् आगच्छतु इति मुरलीनाथं निमन्त्रितवान्। मुरलीनाथः श्वशुरस्य आह्वानम् अङ्गीकुर्वन् इदानीं भवान् आत्मना सह गीतादेवीं नयतु, अहं पर्वदिने आगमिष्यामि इति उक्तवान्। गीतादेवी पित्रा सह मातृगृहं गतवती। द्वित्राणां दिनानाम् अनन्तरं मुरलीनाथः यथावत् सभायां काव्यवाचनं कुर्वन् आसीत्। प्रकृतिसौन्दर्यं कवितायाः विषयः आसीत्। अत्यन्तभावुकतया काव्यं पठन्तं मुरलीनाथम् उद्दिश्य अनिरीक्षिततया कमलचन्द्रः, कविवर्य, बहोः कालात् भवतः काव्यं शृण्वन् अस्मि। भवान् सर्वदा अपि प्रकृतेः एव वर्णनं करोति। भवतः कार्ये सुन्दरं वनं, जलं, पिकस्य कूजनम् इत्यादयः एव विषयाः भवन्ति। जनाः प्रकृतिं सृष्टिकर्तारं च अभिनन्दन्ति। भगवतः प्रतिनिधिः महाराजः अपि प्रजानां प्राणिनां च पालनं करोति। राजा प्रत्यक्षदेवता इति स्मृतयः वदन्ति। किन्तु भवान् महाराजस्य एतत् वैशिष्ट्यं न श्लाघते, तस्य स्पर्शम् अपि न करोति। एतस्य किं कारणम् इति पृष्टवान्। एतम् अनिरीक्षितं प्रश्नं श्रुत्वा मुरलीनाथः दिङ्मूढः अभवत्। महता चिन्तनेन अपि सः उत्तरं दातुं न शक्तवान्। तस्य कारणं तदीयम् आन्तर्यम् एव आसीत्। धनं सम्पादयितुं महाराजस्य सेवां कुर्वतः अपि मुरलीनाथस्य मनसि महाराजस्य विषये विशेषादरः तु न आसीत्। महाराजः कविषु महान्तम् आदरं प्रदर्शयन् भवति चेदपि तस्मिन् महान् अहङ्कारः तु भवति एव इति मुरलीनाथस्य चिन्तनम् आसीत्। करुणामयः रक्षकः च साक्षात् भगवान् एकः एव इति मुरलीनाथः दृढतया विश्वसितवान् आसीत्। एतस्मात् कारणात् एव मुरलीनाथः भगवन्तं तस्य सृष्टिं च अधिकृत्य एव काव्यस्य रचनां करोति स्म, न अन्यविषयम् अधिकृत्य।
मुरलीनाथस्य अधैर्यम् अनुत्तरं च दृष्ट्वा वयोवृद्धः कविः गङ्गभट्टः प्रभो एषः कश्चन लघुप्रश्नः। एतस्य अपि उत्तरं दातुम् अशक्तः अस्ति मुरलीनाथः। अतः मम तु भासते यत् भवती एतस्य सद्भावना नास्ति इति उक्तवान्। गङ्गभट्टस्य वचनानि श्रुत्वा कमलचन्द्रस्य महान् कोपः आगतः। भोः मुरलीनाथ, दैनन्दिनस्य वेतनस्य प्राप्त्यर्थम् अत्र आगत्य भवता मनसः वञ्चनं करणीयं नास्ति। भवान् मत्तः धनसाहाय्यं खलु अपेक्षते? तदर्थं प्रतिदिनं भवतः गृहं प्रति अहम् एव भक्ष्यभोज्यादिकं प्रेषयिष्यामि। तत् खादित्वा सन्तोषेण इष्टानुसारं काव्यं रचयतु इति कोपेन उक्तवान्। सभायां विद्यमानानां सर्वेषां पुरतः उक्तानि कमलचन्द्रस्य कठोरवचनानि श्रुतवतः मुरलीनाथस्य अपमाननम् अभवत्। किमपि उत्तरं दातुम् अशक्तः सः महाराजं नमस्कृत्य शिरः अवनमय्य सभातः निर्गतवान्। राजास्थाने प्रवृत्तम् एतत् अपमाननम् एव मुरलीनाथस्य मनसि पुनः पुनः आवर्तते स्म। अतः सः रात्रौ निद्रां कर्तुम् अपि न शक्तवान्। राजभवनतः आगतं भक्ष्यं भोज्यं च विषम् इव भासते स्म। अतः किमपि न खादति स्म सः। एवं निद्राम् आहारं च विना मनोनिग्रहं कर्तुं सर्वथा अशक्तः मुरलीनाथः सप्ताहाभ्यन्तरे एव नितरां कृशकायः अभवत्। अथ कदाचित् मुरलीनाथः गृहं त्यक्त्वा मध्याह्नसमये ग्रामसमीपपर्यन्तं गतवान्। तत्र विद्यमानस्य कस्यचित् वृक्षस्य अधः शयनं कृतवान्। परितः उद्यानम् आसीत्। उद्याने एका झरी अपि प्रवहति स्म। सुखकरवातावरणेन मुरलीनाथस्य श्रान्तता दूरीकृता अभवत्। महाराजस्य निन्दां श्रुत्वा खेदम् अनुभवतः मुरलीनाथस्य आत्मविश्वासः जागरितः अभवत्। नवोत्साहं प्राप्तवान् सः पुनः महाराजस्य सान्निध्यं कथं सम्पादयामि इति चिन्तयन् उपविष्टवान् आसीत्। तस्मिन् समये कश्चन युवकः मन्दहासपूर्वकं तस्य समीपम् आगत्य तं नमस्कृतवान्। मुरलीनाथः अपि तं नमस्कृत्य भवान् कः, कुतः आगतवान् भवान् इति पृष्टवान्। तदा युवकः हसन् मम नाम विष्णुभट्टः इति। अहं भवतः पत्न्याः गीतादेव्याः मातृगृहस्य प्रतिवेशी अस्मि। विवाहसमये भवन्तं दृष्टवान् आसम् इति उक्तवान्। मुरलीनाथः शिरः चालयन् मौनम् आश्रितवान् आसीत्। धनुर्माससमये आस्थाने भवतः विशेषकाव्यवाचनं भविष्यति इति गीतादेवी उक्तवती। तत् श्रोतुम् आगतः अहम्। भवतु अस्मिन् समये अनिरीक्षिततया किमर्थम् अत्र आगतवान् भवान् इति विष्णुभट्टः पृष्टवान्। मुरलीनाथः तत्क्षणमेव उत्तरं दातुं न शक्तवान्। तदा विष्णुभट्टः एव पुनरपि किमर्थम् इति न जाने, भवान् अशान्त्या अस्ति इति भाति मम। भवती खेदस्य उत्पादिका कापि घटना सञ्जाता वा इति पृष्टवान्। विष्णुभट्टस्य आत्मीयतापूर्णं व्यवहारं दृष्टवतः मुरलीनाथस्य मनसि अभासत यत् प्रवृत्तं सर्वं निवेदनीयम् इति। यतः विष्णुभट्टः मुरलीनाथस्य काव्यवचनं श्रोतुम् आस्थानं प्रति प्रस्थितवान् आसीत्। अतः मुरलीनाथः विष्णुभट्टं प्रवृत्तं सर्वं विस्तारेण निवेदितवान्। मुरलीनाथस्य कथनानन्तरं विष्णुभट्टः हसन् अहं भवतः समस्यायाः परिहारं वदामि वा इति पृष्टवान्। अस्तु वदतु तावत् इति उक्तवान् मुरलीनाथः। कविवर्य,
महाराजस्य विषये भवतः मनसि या दुर्भावना अस्ति सा आदौ अपनेतव्या। महाराजस्य दर्पः अहङ्कारः च सहजः, किन्तु तावता सः कवीन् अपेक्षया पश्यति इति न। प्राचीने काले बहवः राजानः प्रतिभां पुरस्कुर्वन्तः सरस्वतीपुत्राणां पादौ स्वयं क्षालितवन्तः, सुवर्णाभरणादिभिः पुरस्कृतवन्तः च दृश्यन्ते। केचन तु कवीन् सरस्वतीस्वरूपान् भावयन्तः शिबिकायाम् उपवेश्य शिबिकावाहने स्वयं प्रवृत्ताः अपि दृश्यन्ते। एतत् सर्वं भवता अविदितं न इति अहं भावयामि इति गाम्भीर्यमिश्रितेन मृदुस्वरेण उक्तवान् विष्णुभट्टः। विष्णुभट्टस्य वाक्ये स्थितं सत्यांशं दृष्ट्वा मुरलीनाथः आत्मावलोकनं कृतवान्। तदा स्वस्य दोषं ज्ञातवतः तस्य लज्जा अभवत्। तस्य मुखदर्शनात् एव भासते स्म यत् एतस्मिन् परिवर्तनं जातम् अस्ति इति। एतत् दृष्ट्वा विष्णुभट्टः सुमधुरतया एकां कवितां गीतवान्। कवितायाः सारांशः एवम् अस्ति। यमुनातीरे उपविश्य मुरलीधरः मृदुमधुरतया वेणुगानं कुर्वन् आसीत्। तस्य वेणुनादं श्रुत्वा यमुनानदी सन्तोषेण प्रवहन्ती आसीत्। परन्तु तीरे विद्यमानेषु वंशेषु केचन वंशाः मुरलीधरस्य हस्ते विद्यमानात् वंशखण्डात् मधुरनादं श्रुत्वा ईर्ष्यां प्राप्तवन्तः आसन्। कथञ्चित् नद्याः दृष्टिः परिवर्तनीया इति चिन्तयित्वा ते आत्मानं कम्पयन्तः चित्रविचित्रशब्दान् सृजन्ति स्म। तं शब्दं श्रुत्वा यमुना जुगुप्सां प्राप्तवती। वंशानां विचित्रं शब्दं श्रुत्वा यमुना पूर्वं यं वेणुगानं मधुरतरं भावयति स्म तम् एव इदानीं मधुरतमं भावितवती। अतः तीरे विद्यमानस्य मुरलीधरस्य समीपं गन्तुम् उत्साहेन प्रवहति स्म सा। यमुनानदी इव स्थितं गम्भीरवदनं कमलचन्द्रं सः मुरलीधरः रक्षतु। विष्णुभट्टस्य कवितां श्रुत्वा मुरलीनाथः स्फूर्तिं प्राप्य आनन्दपरवशः सन् अविदिततया एव करताडनं कृतवान्। उत्तमं विष्णुभट्ट, निसर्गस्य वर्णने अहमेव श्रेष्ठः इति मम मनसः कोणे कुत्रापि कश्चन अहङ्कारः आसीत्। सः समूलं नष्टः अभवत्। अपूर्वा प्रतिभा भवतः, निरूपणशैली अपि अपूर्वा एव इति हसन् सन्तोषं विष्णुभट्टम् उक्तवान् मुरलीधरः। तदा विष्णुभट्टः, एतां कवितां भवतः कृते एव रचितवान् अस्मि महानुभाव इति उक्तवान्। भवतः कवितायाः भावार्थः मया ज्ञातः। मां दृष्ट्वा ये असूयां कुर्वन्ति स्म ते एव महाराजस्य मनसः परिवर्तनं कृतवन्तः स्युः इति खलु भवतः आशयः इति उक्तवान् मुरलीनाथः। तदा विष्णुभट्टः, गङ्गभट्टः इत्यादयः भवतः पाण्डित्यं दृष्ट्वा असूयां कुर्वन्ति इति गीतादेवी माम् उक्तवती आसीत्। यदि तेषु ईर्ष्या न स्यात् तर्हि ते सभायां भवतः अपमाननं न करिष्यन् इति उक्तवान्। भवतः कथने सत्यांशः स्यात्। तावतां पण्डितानां मध्ये महाराजः यदा प्रश्नं कृतवान् तदा किम् उत्तरं वक्तव्यम् इति मया न ज्ञातम्। इदानीं पुनः आस्थानं गत्वा भवता उक्ता कविता महाराजस्य पुरतः मया वक्तव्या इति खलु भवतः अभिप्रायः इति मुरलीनाथः पृष्टवान्। सत्यं महानुभाव, किञ्चित् रूपपरिवर्तनं कृत्वा भवान् एकान्ते महाराजेन मिलित्वा काव्यवचनं करोतु। कवितायाः अन्तिमः भागः महाराजस्य विषये भवतः अनादारः कोऽपि नास्ति इति भावम् अभिव्यञ्जयति।
इति मुरलीनाथम् उक्तवान् विष्णुभट्टः। किन्तु मुरलीनाथः मौनं तिष्ठन् चिन्तामग्नः इव दृश्यते स्म। एतस्य श्रवणस्य अनन्तरम् अपि कवितायाः स्वीकारः करणीयः वा न वा इति सन्देहं प्राप्तवान् अस्ति मुरलीनाथः। इति जानन् विष्णुभट्टः पुनः उक्तवान्, महानुभाव, अन्येन कविना रचितं काव्यं कथम् अहं स्वीकरिष्यामि इति खलु भवतः सन्देहः? अलं सन्देहेन एषा कविता भवतः कृते एव विशेषतया मया रचिता अस्ति। भवान् गीतादेवीं यथा स्वीकरोति तथैव एतां कविताकन्याम् अपि स्वीकरोतु इति। तथापि मुरलीनाथः आत्माभिमानस्य कारणतः कवितास्वीकारे अनादरं प्रकटयन् आसीत्। एतावत् उक्तं चेत् अपि एषः कवितास्वीकारं न अङ्गीकरोति खलु? कथम् अङ्गीकारणीयम् इति विष्णुभट्टः क्षणकालं चिन्तितवान्। ततः सः शिरसि विद्यमानम् उष्णीषम् अपनीतवान्। मुखे स्थितं श्मश्रुः अपि निष्कासितवान्। तस्मिन् क्षणे उत्फुल्लकमलम् इव भासमानां मन्दहासमूर्तिं पुरतः दृश्यमानां गीतादेवीं दृष्ट्वा मुरलीनाथः स्तम्भीभूतः अभवत्। क्षणाभ्यन्तरे आत्मानं निगृह्य सः गीते इति आश्चर्येण सन्तोषेण च उक्तवान्। तदा गीतादेवी हसन्ती आर्य इति स्त्रीस्वरेण उक्त्वा पुनरपि पुरुषस्वरम् आश्रित्य किञ्चित् उक्त्वा ततः सहजस्वरेण सभायां भवतः अपमानः कृतः इति, ततः भवान् सभातः बहिः निर्गतवान् इति च मम पितुः शिष्याः माम् उक्तवन्तः। झटिति अहं ततः प्रस्थितवती। मम पिता अपि मया सह आगन्तुम् उद्युक्तः आसीत्, परन्तु अहमेव मास्तु इति तम् उक्तवती। अहं सहजतया आगत्य कामपि सूचनां ददामि चेत् भवान् न अङ्गीकरोति इति भयेन अहं पुरुषवेषं धृत्वा अत्र आगतवती। मम कवितायाः साहाय्येन निस्सङ्कोचं स्वसमस्यापरिहारं प्राप्नोतु भवान् इति उक्तवती। आश्चर्येण तस्याः वचनानि शृण्वन् स्थितः मुरलीनाथः अनङ्गीकारपूर्वकं शिरसः चालनेन कवितास्वीकारे असम्मतिं प्रदर्शितवान्। एतावत् कृतं चेत् अपि एषः मदीयां कवितां स्वीकर्तुं सिद्धः नास्ति खलु इति चिन्तयित्वा खिन्ना गीतादेवी, किमर्थम् आर्य, भवान् किमर्थम् एतां कवितां न स्वीकरोति इति सगद्गदं पृष्टवती। मुरलीनाथः क्षणकालस्य मौनस्य अनन्तरं, गीते, भवत्या रचिता कविता स्वीकरणीया वा न वा इति चिन्तनं मम मौनस्य कारणं न। मया किं करणीयम् इति अजानन् अहं मौनं स्थितवान् अस्मि। स्त्रीणां विषये अपेक्षा, महाराजे अनादरः, सभायां जातः अपमानः च इति एते त्रयः अंशाः मयि सुदृढं स्थिताः कलङ्कवृक्षाः। एतान् त्रीन् अपि वृक्षान् एकेन एव बाणेन पातितवती भवती निश्चयेन असामान्या। अस्मिन् काले भवती एव वदतु, मया किं करणीयम् इति। अहं भवतीं शरणं गतः अस्मि। भवतीं भवत्याः सज्जनतां च पुरस्कर्तुं शरणागतेः ऋते न अन्यः मार्गः इति अहं भावयामि इति उक्त्वा पत्न्याः पादौ ग्रहीतुम् उद्युक्तः अभवत्। पत्युः जातं परिवर्तनं दृष्ट्वा गीतादेवी आनन्दाश्रूणि श्रावयन्ती तदीयं पादपतनं निवारयन्ती अलम् अनुचितकृत्येन, भवान् मम वचनम् अङ्गीकृतवान् यत् तेनैव अहं पुरस्कृता अस्मि। भवती यत् महत् परिवर्तनं जातं ततः तु अहं स्वर्गसुखम् एव प्राप्तवती अस्मि इति उक्तवती। तदनन्तरं तौ द्वौ अपि निसर्गसौन्दर्यस्य आस्वादनं कृत्वा राजधानीं प्रति प्रस्थितवन्तौ।
तदनन्तरदिने मुरलीनाथः वेषं परिवर्त्य गीतादेव्या उक्तं कवितां श्रावयित्वा पुनः महाराजस्य आदरं प्राप्तवान्। केषाञ्चित् दिनानाम् अनन्तरं मुरलीनाथः महाराजस्य पुरतः पूर्वं प्रवृत्तं सर्वं मुक्तवान्। पत्न्याः गुप्तवेषधारणं, कवितावाचनं, ततः स्वस्मिन् जातं परिवर्तनं च महाराजं विस्तरेण निवेद्य सः पत्नीं श्लाघितवान्। महाराजः अपि सर्वं श्रुत्वा सन्तुष्टः सन् गीतादेव्याः पाण्डित्यं श्लाघितवान्। गच्छता कालेन मुरलीनाथः गीतादेव्याः सहकारेण उत्तमकाव्यानि रचितवान्। परन्तु सर्वेषां काव्यानां शीर्षिकायाः अधः विष्णुभट्टविरचितम् इति लिखितवान्। कथा समाप्ता।